महात्मगान्धिनः सार्धैकशततमे जयन्त्यवसरे चलच्चित्रजगतः प्रमुखैः समं प्रधानमन्त्रिणो मेलनं गान्धिनः आदर्शविचाराः लोकप्रियाः विधातुं चलच्चित्रजगत् श्लाघितं प्रधानमन्त्रिणा हरियाणा महाराष्ट्रयोः श्वो मतदानम् मतगणना चापि ह्यः सायम् फिलीपीन्स यात्रारतेन राष्ट्रपतिना रामनाथ कोविन्देन हरियाणा महाराष्ट्रयोः श्वो मतदानं चतुर्विंशे दिनांके मतगणना चापि ह्यः सायं द्वयोः राज्ययोः फिलीपीन्स यात्रारतेन राष्ट्रपतिना रामनाथ कोविन्देन मनीलायां प्रबोधितं भारत फिलीपीन्स व्यापार सम्मेलनं चतुर्थं आसियान भारत व्यापार सम्मेलनं चापि ब्रिटेन देशस्य संसदि ब्रेक्जिट इत्यस्मिन् ऐतिहासिके मतदाने पराजयानन्तरं प्रधानमन्त्रिणा बोरिस जॉनसनेन यूरोपीय संघं प्रेषितं हस्ताक्षररहितं अनुरोधपत्रम् पूर्वं जॉनसनेन ब्रेक्जिट इत्यमुं अक्टूबर मासस्य एकत्रिंशत् दिनांकतः अग्रे आनेतुं घोषितम् क्रीडावार्तासु राज्यां क्रीड्यमाणे भारताफ्रीका देशयोः तृतीये अन्तिमे च क्रिकेट निकषद्वन्द्वे रोहितशर्मणः शतकीय प्रदर्शनबलात् भारतस्य भद्रतरा स्थितिः अभिवादये अहमस्मि लता अत्र भवतां भवतीनां च स्वागतं डीडी न्यूज वार्ता प्रसारणे अस्मिन् अथ वार्ताः महात्मगान्धिनः सार्धैकशततमीं जन्मजयन्तीमुपलक्ष्य प्रधानमन्त्री गतदिने चलच्चित्रजगतः कलाजगतश्च प्रमुखैः समं मेलनं व्यदधात् गान्धिनः आदर्शान् स्मरन् प्रधानमन्त्री नरेन्द्रमोदी व्यज्ञापयत् यत् साधारणजीवनशैल्याः पर्यायत्वेन महात्मागान्धी जीवति स्म पुनरपि तदीयविचारैः जगत् प्रभावितम् कलाजगतः कार्यगतान् श्लाघता प्रधानमन्त्रिणोक्तं यत् असीमा सृजनात्मिका शक्तिः एतदुपयोगः देशोत्कर्षाय भवेत् अमुनोक्तं गतसप्ताहे भारतयात्रारतेन चीनराष्ट्रपतिनापि तद्देशे ख्यातानि भारतीयचलच्चित्राणि श्लाघितानि अभिनेतारं आमिरखानं शाहरुखखानं समेत्य नैके कलाकाराः चलच्चित्रमाध्यमेन गान्धिनो विचारान् भूयोऽपि प्रचारयितुं कार्याचरणं विधास्यन्तीति समुदीरितवन्तः प्रधानमन्त्रिणा सह समनुष्ठित एषः संवादः कलाकारैः प्रेरणादायकः प्रोदीरितवन्तः राष्ट्रपतिना रामनाथकोविन्देन शनिवासरे मनीलायां समायोजिते भारत फिलीपीन्स व्यापार सम्मेलनम् आसियान भारत व्यापार सम्मेलनञ्च सम्बोधितम् राष्ट्रपतिना प्रोक्तं यत् फिलीपीन्स देशः आसियान क्षेत्रे भारतस्य नैसर्गिकः सहयोगी वर्तते तेन गदितं यत् उभयोः देशयोर्मध्ये व्यापार सम्बन्धान् दृढीकर्तुमपि प्रयासाः विधीयन्ते राष्ट्रपतिना भणितं यत् आसियान भारत व्यापार सहयोगे 21% वृद्धिः समाकलिता 22,000 यावत् च भारतस्य आसियान मध्ये व्यापारः 200 बिलियन अमेरिकी डॉलर परिमितम् अधिगन्तुं संभावना विद्यते लास्ट ईयर अलोन द ट्रेड इंक्रीज्ड बाय 19% to reach 96.79 billion US dollars. However, we still have a long distance to cover to reach the target of 200 billion US dollars by 2022. Effective use of existing mechanisms, particularly the ASEAN India Business Council, can go a long way in realizing this goal.
महाराष्ट्र विधानसभा निर्वाचनाय प्रचाराभियानं गतसायं समाप्तिं गतम्। मतदानानि श्वः समायोजयिष्यन्ते। राज्ये 88-200 आसनानां कृते विभिन्न राजनैतिक दलानां वरिष्ठ नेतृभिः स्वपक्षे मतदानाय सर्वतोभावेन मतदातारः समाकृष्टाः। तत्र हि 61-690 मतदातृणां सौविध्यर्थं मतदातृ प्रमाणपत्रस्य प्रयोगो भविता। राज्ये 90,00,000+ निवासिनो मताधिकार प्रयोग पूर्वकं प्रत्याशिनां भाग्य निर्णयं विधास्यन्ति। निर्वाचनायोगेन तत्र 50-300 विशिष्टानि सखीति नामाधारितानि मतदान केन्द्राणि स्थापितानि सन्ति। तत्र महिला प्रबंधकानां नियोजनं विहितमस्ति। सुरक्षा स्थितिं निध्याय राज्ये सुदृढ़ सुरक्षा प्रबंधाः समुपकल्पिताः सन्ति। हरियाणा विधानसभा निर्वाचनाय प्रचाराभियानानि गतसायं अवसितानि। प्रधान सभायाः 90 आसनेभ्यः समायोजयिष्यमाणाय मतदानाय राज्ये 78,5,29,000 मतदानकेन्द्राणि प्रतिष्ठापितानि सन्ति। अत्रान्तरे निर्वाचनायोगेन 3,000 मतदानकेन्द्राणि संवेदनशीलानि, तदनु 100 अतिसंवेदनशीलानि मतदानकेन्द्राणि समुद्घोषितानि। वित्तमन्त्रिणा निर्मला सीतारमणेन प्रोदीरितं यत् भारतं आर्थिकवृद्धिं आर्थिकविकासञ्च सुदृढीकर्तुं प्रतिबद्धम्। वाशिङ्ग्टने अन्ताराष्ट्रिय मुद्राकोषस्य वार्षिकम् उपवेशनं सम्बोधयता वित्तमन्त्रिणा प्रोक्तं यत् भारतं राजकोषीयव्यवस्थां सुदृढीकर्तुं प्रयत्नरतमस्ति। वित्तीयवर्षेऽस्मिन् वृद्धिदरः 3.3% अनुमानितः। वित्तमन्त्रिणोक्तं यत् देशस्य विकासे मन्दगतिकारणात् समुत्पन्नानां समस्यानां समाधानाय मोदी प्रशासनेन परिष्कारात्मक योजनानां रूपरेखा निर्मितास्ति। ब्रिटेन देशस्य सांसदैः प्रधानमन्त्रिणः बोरिस जॉनसनस्य ब्रेक्जिट सन्धिः इत्यस्मिन् शनिवासरे किमपि निर्णय अवरोधनस्य पक्षे मतदानं विहितम्। सांसदैः तर्कितं यत् सन्धिपत्रस्य विषयान् अधिगन्तुं समयः अपेक्ष्यते। सांसदैः एकस्य संशोधनस्य समर्थनं व्यधायि यस्मिन् सर्वकारात् ब्रेक्जिट कृते अग्रिमवर्षस्य जनवरी मासं यावत् समयं निर्णेतुम् अनुरोधः कृतः। कन्जर्वेटिव दलस्य सांसदा ओलिवर लैटविन द्वारा प्रस्तुतस्य संशोधनस्य पक्षे 22,300 अथ च विपक्षे 6,300 मतानि जातानि। ब्रिटेन देशं यूरोपीय संघात् बहिर्नेतुं समयसीमा अक्टूबर मासस्य 31 दिनांकतः विद्यते। दिल्ली हाफ मैराथन इति प्रतियोगितायाः 15वां संस्करणम् अद्य आयोजयिष्यते। धावनप्रतियोगितायां भागग्रहीतारः जवाहरलाल नेहरू क्रीडाङ्गणे जयसिंह मार्गे च एकत्रिताः भविष्यन्ति। इयं प्रतियोगिता जवाहरलाल नेहरू क्रीडाङ्गणतः प्रारभ्य 10 किलोमीटरमितं क्षेत्रं परिक्रम्य पुनः जवाहरलाल नेहरू क्रीडाङ्गणे समाप्ता भविष्यति। भारत दक्षिणाफ्रीका देशयोर्मध्ये अनुवर्तमानायाः क्रिकेट निकष स्पर्धायाः तृतीये अन्तिमे च द्वन्द्वे भारतेन त्रिक्रीडक क्षतिपूर्वकं 24,200 धावनांकाः समर्जिताः। भारतीय दल प्रमुखेण विराट कोहलिना पणकं विजित्य प्रथमं क्रीडितुं निर्णयः विहितः। प्रारम्भे भारतस्य स्थितिः भद्रतरा न जाता। मयंकाग्रवालः 10 धावनांकान् समर्ज्य क्रीडातो बहिर्भूतः। चेतेश्वर पुजारा च त्वरितमेव क्रीडातो बहिर्भूतः। दलप्रमुखः विराट कोहली च 12 धावनांकान् समर्ज्य शीघ्रमेव क्रीडातो बहिर्भूतः। रोहित शर्मणा अजिंक्य रहाणे इत्यस्य सहयोगेन भारतस्य स्थितिः सुदृढीकृता। रोहित शर्मणा शतकं, अजिंक्य रहाणे इत्यनेन अर्धशतकम् अधिगतम्।
प्रियाः दर्शकाः, वार्तावली इति साप्ताहिकस्य संस्कृत कार्यक्रमस्य नूतनांकस्य प्रसारणम् अद्य मध्याह्ने 12:30 डीडी न्यूज वाहिन्या विधास्यते. Virtual understanding of the average human being was at a much more refined, much more divinely perceptive state. वार्ता संस्करणमेतत् संपद्यते अधुना अभिनव वार्ताभिः सह पुनः उपस्थास्यामः भूयात् तावत् मंगलम्.